सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका साधना शर्मा। प्रथमं मुख्याः वार्ताः। प्रधानमंत्री श्री नरेन्द्र मोदी अद्य दशलक्ष कर्मिणां कृते आजीविका प्रदान अभियानान्तर्गते रोजगार इति आजीविका मेलनस्य शुभारम्भं करिष्यति। प्रधानमंत्री श्री नरेन्द्र मोदी अद्य मध्य प्रदेशे अन्तर्जालीय पटल माध्यमेन प्रधानमंत्री आवास योजनान्तर्गतं लाभार्थिनां कृते गृह प्रवेशे भागं ग्रहीष्यति। उपराष्ट्रपतिः जगदीप धनखड़ः यः जल जीवन सर्वेक्षणम् इत्यस्य अन्तर्जालीय पटलस्य शुभारम्भं विहितवान्। अद्य देशस्य विभिन्नेषु भागेषु धनतेरस पर्व आमान्यते। अपि च क्रीडायां ISSF विश्व लक्ष्य संधान स्पर्धायां सागर डांगी पुरुष कनिष्ठ वर्गीय 10 मीटर मितस्य एयर पिस्टॉल प्रतियोगितायाः दल स्पर्धायां स्वर्ण पदकं रजत पदकं च विजितवान्। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना अद्य दशलक्ष कर्मिणां कृते आजीविका प्रदान अभियानान्तर्गतं रोजगार इति आजीविका मेलनस्य शुभारम्भः करिष्यते। युवभ्यः आजीविकायाः अवसरं प्रदानाय नागरिकाणां कल्याणं सुनिश्चेतुम् अथ च प्रधानमन्त्रिणः निरन्तर प्रतिबद्धतां पूरयितुम् एकं महत्वपूर्णं क्रमं भविष्यति। अभियानम् इदं दृश्य संवाद माध्यमेन प्रारप्स्यते। समारोहेऽस्मिन् प्रथमक्रमे 75 नवनियुक्त युवभ्यः नियुक्तिपत्राणि प्रदास्यन्ते। सम्पूर्णेऽपि राष्ट्रे इच्छितानां नूतन आवेदकानां नियुक्तिः केन्द्र सर्वकारस्य 38 मन्त्रालयेषु विभागेषु च भविष्यति। नियुक्तिनां क्रमः ABC लेवल इति भविष्यति। प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य मध्यप्रदेशे अन्तर्जालीय पटल माध्यमेन प्रधानमन्त्री आवासीय योजनान्तर्गतं 150,000+4 लक्ष लाभार्थीनां कृते गृह प्रवेशे भागं ग्रहीष्यति। अत्र ध्यातव्यमस्ति यत् मध्यप्रदेशे 35,000 कोटि रूप्यकैः 39,00,000 गृहाणि विनिर्मितानि सन्ति। प्रधानमंत्री श्री नरेन्द्र मोदी श्वः अयोध्यायां दीपोत्सवे भागं ग्रहीष्यति। एषः योगी शासनकालस्य 6th दीपोत्सवः वर्तते। अस्मिन् दीपोत्सवे प्रधानमंत्री श्री मोदी प्रथमं वारं भागं ग्रहीष्यति। असौ श्रीराम जन्मभूमि तीर्थक्षेत्रे सायं 5 श्रीरामललायाः पूजनं दर्शनं च करिष्यति। उपराष्ट्रपतिः जगदीप धनखड़ः यः दिवसे जलजीवन सर्वेक्षणम् इत्यस्य अन्तर्जालीय पटलस्य शुभारम्भं विहितवान्। असौ उक्तवान् यत् जलजीवन मिशन इत्यस्य सफलतायै गुणवत्ता मात्रा निरन्तरता च मौलिकरूपेण सिद्धान्ताः सन्ति। नवदिल्ल्यां इंटरपोल महासभायाः 90वें सत्रे केन्द्रीय गृहमन्त्रिणा श्री अमितशाहेन उक्तं यत् पारे सीमं समुपस्थित आतंकवादं विरुध्य सर्वेषां राष्ट्राणां सहयोगस्य आवश्यकता वर्तते, यस्य कृते इंटरपोल इति आवश्यकम्। जम्मू कश्मीरस्य उपराज्यपालः मनोज सिन्हा उक्तवान् यत् निकटवर्तिनां देशानां संकेते नैराश्येन पूरितानि कानिचित् तत्वानि निर्दोषान् नागरिकान् लक्ष्ये सन्धारयन्ति। धनतेरस पर्व अद्य देशस्य विभिन्नेषु भागेषु आमान्यते। ISSF विश्व लक्ष्य संधान स्पर्धायां सागर डांगी पुरुष कनिष्ठ वर्गीय 10 मीटर मितस्य वायु सूक्ष्म गुलि प्रक्षेपणम् इत्यत्र प्रतियोगितायाः दलस्पर्धायाः स्वर्ण पदकं वैयक्तिक रूपेण रजत पदकं च विजितवान् इति वार्ताः।